श्रीगुरुभ्यो नमः। श्रीश्यामला पञ्चाशत्स्वरवर्णमालिका स्तोत्रम्। वन्देऽहं वनजेक्षणां वसुमतीं वाग्देवितां वैष्णवीं शब्दब्रह्ममयीं शशाङ्कवदनां शतोदरीं शङ्करीं षड्बीजां सशिवां समञ्चितपदामाधारचक्रे स्थितां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां बालां भास्करभासमप्रभयुतां भीमेश्वरीं भारतीं माणिक्यां चितहारिणीम् अभयदां योनिस्थितेयं पदां ह्रां ह्रां ह्रीं कमयीं रजस्तमहरीं लम्बीजमोङ्कारिणीं चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां डं ढं नं तथमक्षरीं तव कलान्ताद्याकृतितुर्यगां दं धं नं नवकोटिमूर्तिसहितां नादं सबिन्दुकलां पं फं मन्त्रफलप्रदां प्रतिपदां नाभौ सचक्रे स्थितां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां कं खं गं घमयीं गजास्य जननीं गानप्रियामागमीं चं छं जं झं झणक्वणिघणुघिणु झुङ्कारपादं रमां टं ठं हृदये स्थितां किणिकिणीनादौ करौ कङ्कणां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलाम् आं इं इमयीं इहैव सुखदामीकार उपमां रुं रुं लुं सहवर्णपीठनिलये लूङ्कार ऐं ऐं सदा ॐ औं अन्नमये स्तवनुतामानन्दमानन्दिनीं चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां हं क्षं ब्रह्ममयीं द्विपत्रकमलां भ्रूमध्यपीठे स्थिताम् इडापिङ्गळमध्यदेशगमनामिष्टार्थसन्दायिनीम् आरोह प्रतिरोहयन्त्रभरितां साक्षात् सुषुम्नाकलां चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां ब्रह्मेशादिसमस्तमौनिऋषिभिर्देवैः सदा ध्यायिनीं ब्रह्मस्थाननिवेशिनीं तव कलां तारं सहस्रांशके खव्यं खव्यमयीं खगेशविनुतां खं रूपीमोङ्कारिणीं चिद्रूपां सकलेप्सितार्थवरदां बालां भजे श्यामलां बालामालमनोहरां प्रतिदिनं वाञ्छन्ति वाच्यं पठेत् वेदे शास्त्रविवादकालसमये स्थित्वा सभामध्यमे पञ्चाशत्स्वरवर्णमालिकमियां जिह्वाग्रसंस्था पठेत् धर्मार्था किल कामवीक्षितकृपाः सिद्ध्यन्ति मोक्षं तथा इति श्रीश्यामला पञ्चाशत्स्वरवर्णमालिका स्तोत्रम्।